श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देवे च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। ततो रावणनीतायाः ततो रावणनीतायाः सीताया शत्रुकर्शनः सीताया शत्रुकर्शनः ततो रावणनीतायाः ततो रावणनीतायाः सीताया शत्रुकर्शनः सीताया शत्रुकर्शनः इयेष पदमन्वेष्टुम् इयेष पदमन्वेष्टुम् चारणाचरिते पथि चारणाचरिते पथि इयेष पदमन्वेष्टुम् इयेष पदमन्वेष्टुम् चारणाचरिते पथि चारणाचरिते पथि। ततो रावणनीतायाः सीताया शत्रुकर्शनः इयेष पदमन्वेष्टुम् चारणाचरिते पथि। दुष्करं निष्प्रतिद्वन्द्वम् दुष्करं निष्प्रतिद्वन्द्वम् चिकीर्षन् कर्म वानरः चिकीर्षन् कर्म वानरः दुष्करं निष्प्रतिद्वन्द्वम् दुष्करं निष्प्रतिद्वन्द्वम् चिकीर्षन् कर्म वानरः चिकीर्षन् कर्म वानरः समुदग्रिशिरो ग्रीवो समुदग्रशिरो ग्रीवो गवां पतिरिवां बभौ गवां पतिरिवा भवौ समुदग्रशिरो ग्रीवो समुदग्रशिरो ग्रीवो गवां पतिरिवा बभौ गवां पतिरिवा भवौ। दुष्करं निष्प्रतिद्वन्द्वम् चिकीर्षन् कर्म वानरः समुदग्रशिरो ग्रीवो गवां पतिरिवा भवौ। अथ वैडूर्यवर्णेषु अथ वैडूर्यवर्णेषु शाद्वलेषु महाबलः शाद्वलेषु महाबलः अथ वैडूर्यवर्णेषु अथ वैडूर्यवर्णेषु शाद्वलेषु महाबलः शाद्वलेषु महाबलः धीरः सलिलकल्पेषु धीरः सलिलकल्पेषु विचचार यथा सुखम् विचचार यथा सुखम् धीरः सलिलकल्पेषु धीरः सलिलकल्पेषु विचचार यथा सुखम् विचचार यथा सुखम्। अथ वैडूर्यवर्णेषु शाद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचार यथा सुखम्। द्विजान् वित्रसयन् धीमान् द्विजान् वित्रसयन् धीमान् उरसा पादपान् हरन् उरसा पादपान् हरन् द्विजान् वित्रासयन् धीमान् द्विजान् वित्रासयन् धीमान् उरसा पादपान् हरन् उरसा पादपान् हरन् मृगांश्च सुबहूनिघ्नन् मृगांश्च सुबहूनिघ्नन् प्रवृद्ध इव केसरी प्रवृद्ध इव केसरी मृगांश्च सुबहूनिघ्नन् मृगांश्च सुबहूनिघ्नन् प्रवृद्ध इव केसरी प्रवृद्ध इव केसरी। द्विजान् वित्रासयन् धीमान् उरसा पादपान् हरन् मृगांश्च सुबहूनिघ्नन् प्रवृद्ध इव केसरी। नीललोहितमाञ्जिष्ठ नीललोहितमाञ्जिष्ठ पत्रवर्णैः सितासितैः पत्रवर्णैः सितासितैः नीललोहितमाञ्जिष्ठ नीललोहितमाञ्जिष्ठ पत्रवर्णैः सितासितैः पत्रवर्णैः सितासितैः स्वभावविहितैश्चित्रैः स्वभाव। भावविहितैश्चित्रैः। धातुभिः समलङ्कृतम्। धातुभिः समलङ्कृतम्। स्वभावविहितैश्चित्रैः। स्वभावविहितैश्चित्रैः। धातुभिः समलङ्कृतम्। धातुभिः समलङ्कृतम्। नीललोहितमाजिष्ट पत्रवर्णैः सितासितैः। स्वभावविहितैश्चित्रैः धातुभिः समलङ्कृतम्। कामरूपिभिराविष्टम्। कामरूपिभिराविष्टम्। अभीक्ष्णं सपरिच्छदैः। अभीक्ष्णं सपरिच्छदैः। कामरूपिभिराविष्टम्। कामरूपिभिराविष्टम्। अभीक्ष्णं सपरिच्छदैः। अभीक्ष्णं सपरिच्छदैः। यक्षकिन्नरगन्धर्वैः। यक्षकिन्नरगन्धर्वैः। देवकल्पैश्च पन्नगैः। देवकल्पैश्च पन्नगैः। यक्षकिन्नरगन्धर्वैः। यक्षकिन्नरगन्धर्वैः। देवकल्पैश्च पन्नगैः। देवकल्पैश्च पन्नगैः। कामरूपिभिराविष्टम् अभीक्ष्णं सपरिच्छदैः। यक्षकिन्नरगन्धर्वैः देवकल्पैश्च पन्नगैः। सतस्य गिरिवर्यस्य। सतस्य गिरिवर्यस्य। तले नागवरायुते। तले नागवरायुते। सतस्य गिरिवर्यस्य। सतस्य गिरिवर्यस्य। तले नागवरायुते। तले नागवरायुते। तिष्ठन् कपिवरस्तत्र। तिष्ठन् कपिवरस्तत्र। हृदे नाग इवा बभौ। हृदे नाग इवा बभौ। तिष्ठन् कपिवरस्तत्र। तिष्ठन् कपिवरस्तत्र। हृदे नाग इवा बभौ। हृदे नाग इवा बभौ। सतस्य गिरिवर्यस्य तले नागवरायुते। तिष्ठन् कपिवरस्तत्र हृदे नाग इवा बभौ। सतस्य गिरिवर्यस्य। सतस्य गिरिवर्यस्य। तले नागवरायुते। तले नागवरायुते। तिष्ठन् कपिवरस्तत्र। तिष्ठन् कपिवरस्तत्र। हृदे नाग इवा बभौ। हृदे नाग इवा बभौ। सतस्य गिरिवर्यस्य तले नागवरायुते। तिष्ठन् कपिवरस्तत्र हृदे नाग इवा बभौ। स सूर्याय महेन्द्राय। स सूर्याय महेन्द्राय। पवनायात्मयोनये। पवनायात्मयोनये। स सूर्याय महेन्द्राय। स सूर्याय महेन्द्राय। पवनायात्मयोनये। पवनायात्मयोनये। भूतेभ्यश्चाञ्जलिं कृत्वा। भूतेभ्यश्चाञ्जलिं कृत्वा। चकार गमने मतिम्। चकार गमने मतिम्। भूतेभ्यश्चाञ्जलिं कृत्वा। भूतेभ्यश्चाञ्जलिं कृत्वा। चकार गमने मतिम्। चकार गमने मतिम्। स सूर्याय महेन्द्राय पवनायात्मयोनये। भूतेभ्यश्चाञ्जलिं कृत्वा चकार गमने मतिम्। अञ्जलिं प्राङ्मुखः कुर्वन्। अञ्जलिं प्राङ्मुखः कुर्वन्। पवनायात्मयोनये। पवनायात्मयोनये। अञ्जलिं प्राङ्मुखः कुर्वन्। अञ्जलिं प्राङ्मुखः कुर्वन्। पवनायात्मयोनये। पवनायात्मयोनये। ततो हि ववृधे गन्तुम्। ततो हि ववृधे गन्तुम्। दक्षिणो दक्षिणां दिशम्। दक्षिणो दक्षिणां दिशम्। ततो हि ववृधे गन्तुम्। ततो हि ववृधे गन्तुम्। दक्षिणो दक्षिणां दिशम्। दक्षिणो दक्षिणां दिशम्। अञ्जलिं प्राङ्मुखं कुर्वन् पवनायात्मयोनये। ततो हि ववृधे गन्तुम् दक्षिणो दक्षिणां दिशम्। प्लवंग प्रवरै दृष्टः। प्लवंग प्रवरै दृष्टः। प्लवने कृतनिश्चयः। प्लवने कृतनिश्चयः। प्लवङ्गप्रवरैर्दृष्टः। प्लवङ्गप्रवरैर्दृष्टः। प्लवने कृतनिश्चयः। प्लवने कृतनिश्चयः। ववृधे रामवृद्ध्यर्थम्। ववृधे रामवृद्ध्यर्थम्। समुद्र इव पर्वसु। समुद्र इव पर्वसु। ववृधे रामवृद्ध्यर्थम्। ववृधे रामवृद्ध्यर्थम्। समुद्र इव पर्वसु। समुद्र इव पर्वसु। प्लवङ्गप्रवरैर्दृष्टः। प्लवने कृतनिश्चयः। ववृधे रामवृद्ध्यर्थम्। समुद्र इव पर्वसु। निष्प्रमाणशरीरः सन्। निष्प्रमाणशरीरः सन्। लिलङ्घ इषुरर्णवम्। लिलङ्घ इषुरर्णवम्। निष्प्रमाणशरीरः सन्। निष्प्रमाणशरीरः सन्। लिलङ्घ इषुरर्णवम्। लिलङ्घ इषुरर्णवम्। बाहुभ्यां पीडयामास। बाहुभ्यां पीडयामास। शरणाभ्यां च पर्वतम्। शरणाभ्यां च पर्वतम्। बाहुभ्यां पीडयामास। बाहुभ्यां पीडयामास। शरणाभ्यां च पर्वतम्। शरणाभ्यां च पर्वतम्। निष्प्रमाणशरीरः सन्। लिलङ्घ इषुरर्णवम्। बाहुभ्यां पीडयामास। चरणाभ्यां च पर्वतम्। स च चालाचलश्चापि। स च चालाचलश्चापि। मुहूर्तं कपिपीडितः। मुहूर्तं कपिपीडितः। स च चालाचलश्चापि। स च चालाचलश्चापि। मुहूर्तं कपिपीडितः। मुहूर्तं कपिपीडितः। तरूणां पुष्पिताग्राणां। तरूणां पुष्पिताग्राणां। सर्वं पुष्पमशातयत्। सर्वं पुष्पमशातयत्। तरूणां पुष्पिताग्राणां। तरूणां पुष्पिताग्राणां। सर्वं पुष्पमशातयत्। सर्वं पुष्पमशातयत्। स च चालाचलश्चापि। मुहूर्तं कपिपीडितः। तरूणां पुष्पिताग्राणां। सर्वं पुष्पमशातयत्। तेन पादपमुक्तेन। तेन पादपमुक्तेन। पुष्पौघेन सुगन्धिना। पुष्पौघेन सुगन्धिना। तेन पादपमुक्तेन। तेन पादपमुक्तेन। पुष्पौघेन सुगन्धिना। पुष्पौघेन सुगन्धिना। सर्वतः संवृतः शैलो। सर्वतः संवृतः शैलो। बभौ पुष्पमयो यथा। बभौ पुष्पमयो यथा। सर्वतः संवृतः शैलो। सर्वतः संवृतः शैलो। बभौ पुष्पमयो यथा। बभौ पुष्पमयो यथा। तेन पादपमुक्तेन। पुष्पौघेन सुगन्धिना। सर्वतः संवृतः शैलो। बभौ पुष्पमयो यथा। तेन चोत्तमवीर्येण। तेन चोत्तमवीर्येण। पीड्यमानः स पर्वतः। पीड्यमानः स पर्वतः। तेन चोत्तमवीर्येण। तेन चोत्तमवीर्येण। पीड्यमानः स पर्वतः। पीड्यमानः स पर्वतः। सलिलं सम्प्रसुस्राव। सलिलं सम्प्रसुस्राव। मदं मत्त इव द्विपः। मदं मत्त इव द्विपः। सलिलं सम्प्रसुस्राव। सलिलं सम्प्रसुस्राव। मदं मत्त इव द्विपः। मदं मत्त इव द्विपः। तेन चोत्तमवीर्येण। पीड्यमानः स पर्वतः। सलिलं सम्प्रसुस्राव। मदमत्त इव द्विपः। पीड्यमानस्तु बलिना। पीड्यमानस्तु बलिना। महेन्द्रस्तेन पर्वतः। महेन्द्रस्तेन पर्वतः। पीड्यमानस्तु बलिना। पीड्यमानस्तु बलिना। महेन्द्रस्तेन पर्वतः। महेन्द्रस्तेन पर्वतः। रीतिर्निर्वर्तयामास। रीतिर्निर्वर्तयामास। काञ्चनाञ्जनराजतीः। काञ्चनाञ्जनराजतीः। रीतिर्निर्वर्तयामास। रीतिर्निर्वर्तयामास। काञ्चनाञ्जनराजतीः। काञ्चनाञ्जनराजतीः। पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः। रीतिर्निर्वर्तयामास काञ्चनाञ्जनराजतीः। मुमोच च शिलाशैलो। मुमोच च शिलाशैलो। विशाला सुमनःशिलाः। विशाला सुमनःशिलाः। मुमोच च शिलाशैलो। मुमोच च शिलाशैलो। विशाला सुमनःशिलाः। विशाला सुमनःशिलाः। मध्यमेनार्चिषा जुष्टो। मध्यमेनार्चिषा जुष्टो। धूमराजीरवानलः। धूमराजीरवानलः। मध्यमेनार्चिषा जुष्टो। मध्यमेनार्चिषा जुष्टो। धूमराजीरिवानलः। धूमराजीरिवानलः। मुमोच शिलाशैलो विशाला सुमनःशिलाः। मध्यमेनार्चिषा जुष्टो धूमराजीरिवानलः। गिरिणा पीड्यमानेन। गिरिणा पीड्यमानेन। पीड्यमानानि सर्वतः। पीड्यमानानि सर्वतः। गिरिणा पीड्यमानेन। गिरिणा पीड्यमानेन। पीड्यमानानि सर्वतः। पीड्यमानानि सर्वतः। गुहाविष्ठानि भूतानि। गुहाविष्टानि भूतानि। विनेदुर्विकृतैश्वरैः। विनेदुर्विकृतैश्वरैः। गुहाविष्ठानि भूतानि। गुहाविष्टानि भूतानि। विनेदुर्विकृतैश्वरैः। विनेदुर्विकृतैश्वरैः। गिरिणा पीड्यमानेन पीड्यमानानि सर्वतः। गुहाविष्टानि भूतानि विनेदुर्विकृतैश्वरैः। समहासत्त्वसन्नादः। समहासत्त्वसन्नादः। शैलपीडा निमित्तजः। शैलपीडा निमित्तजः। समहासत्त्वसन्नादः। समहासत्त्वसन्नादः। शैलपीडा निमित्तजः। शैलपीडा निमित्तजः। पृथिवीं पूरयामास। पृथिवीं पूरयामास। दिशश्चोपवनानि च। दिशश्चोपवनानि च। पृथिवीं पूरयामास। पृथिवीं पूरयामास। दिशश्चोपवनानि च। दिशश्चोपवनानि च। समहासत्त्वसन्नादः शैलपीडा निमित्तजः। पृथिवीं पूरयामास दिशश्चोपवनानि च। शिरोभिः पृथुभिः सर्पा। शिरोभिः पृथुभिः सर्पा। व्यक्तस्वस्तिकलक्षणैः। व्यक्तस्वस्तिकलक्षणैः। शिरोभिः पृथुभिः सर्पा। शिरोभिः पृथुभिः सर्पा। व्यक्तस्वस्तिकलक्षणैः। व्यक्तस्वस्तिकलक्षणैः। वमन्तः पावकं घोरम्। वमन्तः पावकं घोरम्। ददंशुर्दशनैशिलाः। ददंशुर्दशनैशिलाः। वमन्तः पावकं घोरम्। वमन्तः पावकं घोरम्। ददंशुर्दशनैशिलाः। ददंशुर्दशनैशिलाः। शिरोभिः पृथुभिः सर्पा व्यक्तस्वस्तिकलक्षणैः। वमन्तः पावकं घोरम् ददंशुर्दशनैशिलाः। तास्तदा सविषैर्दष्टाः। तास्तदा सविषैर्दष्टाः। कुपितैस्तैर्महाशिलाः। कुपितैस्तैर्महाशिलाः। तास्तदा सविषैर्दष्टाः। तास्तदा सविषैर्दष्टाः। कुपितैस्तैर्महाशिलाः। कुपितैस्तैर्महाशिलाः। जज्ज्वलुः पावको दीप्ता। जज्वलुः पावको दीप्ता। बिबिदुश्च सहस्रधा। बिबिदुश्च सहस्रधा। जज्वलुः पावको दीप्ता। जज्वलुः पावको दीप्ता। बिबिदुश्च सहस्रधा। बिबिदुश्च सहस्रधा। तास्तदा सविषैर्दष्टाः कुपितैस्तैर्महाशिलाः। जज्वलुः पावको दीप्ता बिबिदुश्च सहस्रधा। यानि चौषधजालानि। यानि चौषधजालानि। तस्मिन् जातानि पर्वते। तस्मिन् जातानि पर्वते। यानि चौषधजालानि। यानि चौषधजालानि। तस्मिन् जातानि पर्वते। तस्मिन् जातानि पर्वते। विषघ्नान्यपि नागानां। विषघ्नान्यपि नागानां। न शेकुः शमितुं विषम्। न शेकुः शमितुं विषम्। विषघ्नान्यपि नागानां। विषघ्नान्यपि नागानां। न शेकुः शमितुं विषम्। न शेकुः शमितुं विषम्। यानि चौषधजालानि तस्मिन् जातानि पर्वते। विषघ्नान्यपि नागानां न शेकुः शमितुं विषम्। विद्यतेयं गिरिर्भूतैः। विद्यतेयं गिरिर्भूतैः। इति मत्वा तपस्विनः। इति मत्वा तपस्विनः। विद्यतेयं गिरिर्भूतैः। विद्यतेयं गिरिर्भूतैः। इति मत्वा तपस्विनः। इति मत्वा तपस्विनः। प्रस्ता विद्याधरा तस्माद्। प्रस्ता विद्याधरा तस्माद्। उत्पेतुः स्त्रीगणैः सह। उत्पेतुः स्त्रीगणैः सह। प्रस्ता विद्याधरा तस्माद्। प्रस्ता विद्याधरा तस्माद्। उत्पेतुः स्त्रीगणैः सह। उत्पेतुः स्त्रीगणैः सह। विद्यतेयं गिरिर्भूतैः इति मत्वा तपस्विनः। त्रस्ता विद्याधरा तस्माद् उत्पेतुः स्त्रीगणैः सह। पानभूमिगतं हित्वा। पानभूमिगतं हित्वा। हैममासवभाजनम्। हैममासवभाजनम्। पानभूमिगतं हित्वा। पानभूमिगतं हित्वा। हैममासवभाजनम्। हैममासवभाजनम्। पात्राणि च महार्हाणि। पात्राणि च महार्हाणि। करकांश्च हिरण्मयान्। करकांश्च हिरण्मयान्। पात्राणि च महार्हाणि। पात्राणि च महार्हाणि। करकांश्च हिरण्मयान्। करकांश्च हिरण्मयान्। पानभूमिगतं हित्वा हैममासवभाजनम्। पात्राणि च महार्हाणि करकांश्च हिरण्मयान्। लेख्यानुचावचान् भक्ष्यान्। लेख्यानुचावचान् भक्ष्यान्। मांसानि विविधानि च। मांसानि विविधानि च। लेख्यानुचावचान् भक्ष्यान्। लेख्यानुचावचान् भक्ष्यान्। मांसानि विविधानि च। मांसानि विविधानि च। आर्षभाणि च चर्माणि। आर्षभाणि च चर्माणि। खड्गांश्च कनकत्सरून्। खड्गांश्च कनकत्सरून्। आर्षभाणि च चर्माणि। आर्षभाणि च चर्माणि। खड्गांश्च कनकत्सरून्। खड्गांश्च कनकत्सरून्। लेख्यानुचावचान् भक्ष्यान् मांसानि विविधानि च। आर्षभाणि च चर्माणि खड्गांश्च कनकत्सरून्। कृतकण्ठगुणाक्षीभा। कृतकण्ठगुणाक्षीभा। रक्तमाल्यानुलेपनाः। रक्तमाल्यानुलेपनाः। कृतकण्ठगुणाक्षीभा। कृतकण्ठगुणाक्षीभा। रक्तमाल्यानुलेपनाः। रक्तमाल्यानुलेपनाः। रक्ताक्षा पुष्कराक्षाश्च। रक्ताक्षा पुष्कराक्षाश्च। गगनं प्रतिपेदिरे। गगनं प्रतिपेदिरे। रक्ताक्षा पुष्कराक्षाश्च। रक्ताक्षा पुष्कराक्षाश्च। गगनं प्रतिपेदिरे। गगनं प्रतिपेदिरे। कृतकण्ठगुणाक्षीपा रक्तमाल्यानुलेपनाः रक्ताक्षा पुष्कराक्षाश्च गगनं प्रतिपेदिरे। हारनूपुरकेयूर। हारनूपुरकेयूर। पारिहार्यधरा स्त्रियः। पारिहार्यधरा स्त्रियः। हारनूपुरकेयूर। हारनूपुरकेयूर। पारिहार्यधरा स्त्रियः। पारिहार्यधरा स्त्रियः। विस्मिता सस्मितास्तस्तुः। विस्मिता सस्मितास्तस्तुः। आकाशे रमणैः सह। आकाशे रमणैः सह। विस्मिता सस्मितास्तस्तुः। विस्मिता सस्मितास्तस्तुः। आकाशे रमणैः सह। आकाशे रमणैः सह। हारनूपुरकेयूर पारिहार्यधरा स्त्रियः विस्मिता सस्मितास्तस्तुः आकाशे रमणैः सह। दर्शयन्तो महाविद्याम्। दर्शयन्तो महाविद्याम्। विद्याधरमहर्षयः। विद्याधरमहर्षयः। दर्शयन्तो महाविद्याम्। दर्शयन्तो महाविद्याम्। विद्याधरमहर्षयः। विद्याधरमहर्षयः। सप्रियास्तस्तुराकाशे। सप्रियास्तस्तुराकाशे। वीक्षां चक्रुश्च पर्वतम्। वीक्षां चक्रुश्च पर्वतम्। सप्रियास्तस्तुराकाशे। सप्रियास्तस्तुराकाशे। वीक्षां चक्रुश्च पर्वतम्। वीक्षां चक्रुश्च पर्वतम्। दर्शयन्तो महाविद्याम् विद्याधरमहर्षयः सप्रियास्तस्तुराकाशे वीक्षां चक्रुश्च पर्वतम्। शुश्रुवुश्च तदा शब्दम्। शुश्रुवुश्च तदा शब्दम्। ऋषीणां भावितात्मनाम्। ऋषीणां भावितात्मनाम्। शुश्रुवुश्च तदा शब्दम्। शुश्रुवुश्च तदा शब्दम्। ऋषीणां भावितात्मनाम्। ऋषीणां भावितात्मनाम्। चारणानां च सिद्धानां। चारणानां च सिद्धानां। स्थितानां विमलेम्बरे। स्थितानां विमलेम्बरे। चारणानां च सिद्धानां। चारणानां च सिद्धानां। स्थितानां विमलेम्बरे। स्थितानां विमलेम्बरे। शुश्रुवुश्च तदा शब्दम् ऋषीणां भावितात्मनां चारणानां च सिद्धानां स्थितानां विमलेम्बरे। एष पर्वतसङ्काशो। एष पर्वतसङ्काशो। हनुमान् मारुतात्मजः। हनुमान् मारुतात्मजः। एष पर्वतसङ्काशो। एष पर्वतसङ्काशो। हनुमान् मारुतात्मजः। हनुमान् मारुतात्मजः। तितीर्षति महावेगः। तितीर्षति महावेगः। सागरं मकरालयम्। सागरं मकरालयम्। तितीर्षति महावेगः। तितीर्षति महावेगः। सागरं मकरालयम्। सागरं मकरालयम्। एष पर्वतसङ्काशो हनुमान् मारुतात्मजः तितीर्षति महावेगः सागरं मकरालयम्। रामार्थं वानरार्थं च। रामार्थं वानरार्थं च। चिकीर्षन् कर्म दुष्करम्। चिकीर्षन् कर्म दुष्करम्। रामार्थं वानरार्थं च। रामार्थं वानरार्थं च। चिकीर्षन् कर्म दुष्करम्। चिकीर्षन् कर्म दुष्करम्। समुद्रस्य परं पारम्। समुद्रस्य परं पारम्। दुष्प्रापं प्राप्तुमिच्छति। दुष्प्रापं प्राप्तुमिच्छति। समुद्रस्य परं पारं। समुद्रस्य परं पारं। दुष्प्रापं प्राप्तुमिच्छति। दुष्प्रापं प्राप्तुमिच्छति। रामार्तं वानरार्तं च चिकीर्षन् कर्म दुष्करम्। समुद्रस्य परं पारं दुष्प्रापं प्राप्तुमिच्छति।